श्रीगुरुभ्यो नमः। हरिः ओम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वेस्मारं भगारेषु त्रयस्त्रीभुवनेश्वराः देवार्थिसम्पुनां सिद्धि वन्दे सारजनार्दनः वेदः शिवशिवो वेदो वेदध्यायि सदाशिव तस्मात् नित्यप्रयुक्तेन वेद एव सदा पठेत्। ॐ हरिः ॐ नो भदराः क्रतावो यन्तो विश्वातो दवधासो अपरीतास उदभिदः देवानो यथा सदामितविरोधे असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मातुर्रुजो यतां देवानाग्निरातिरभिनो निवर्ततां देवानागो सख्यामुपासे देवा वयं देवान आयो प्रतिरन्तो जीवसेत।